नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। विना वेङ्कटेश ननाथो ननाथ सदा वेङ्कटेश स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। नमः श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनां श्रीवेङ्कट निवासाय श्रीनिवासाय ते नमः। श्रौत स्मार्त आदिकं कर्म निखिलं येन सूत्रितं तस्मै समस्त वेदार्थ विधे विखनसे नमः। श्री गोविंद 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 श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे श्री वेंकटाचले श्री श्रीनिवासस्वामिनः दिव्यसन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चांद्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियः पतेः पुरुषोत्तमस्य श्रीमते अखिलांडकोटि ब्रह्मांडनायकस्य शेषाचल क्षेत्र निवासिनः श्री श्रीनिवासस्वामिनः ప్రీత్యర్థం మమ. అందరూ మీ మీ గోత్రాలను స్మరించుకోండి, మీ యొక్క పేరు స్మరించుకోండి, మీ యొక్క భార్య పేరు స్మరించుకోండి, మీ యొక్క పిల్లల పేర్లను మీ కుటుంబ సభ్యుల పేర్లను స్మరించుకొని మీ యొక్క కోరికలను స్వామివారికి మనస్సులో విన్నవించుకోండి. చెప్పండి. మమ సహకుటుంబానాం సబాంధవానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ సిద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే సర్వకార్య ఆనుకూల్య సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః పరిపూర్ణ అనుగ్రహ కృపాకటాక్ష వీక్షణాం సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీ శ్రీనివాస స్వామినః వైవాహిక మహోత్సవం శ్రీ వైఖానస భగవచ్ఛాస్త్ర ఉక్తమార్గేణ ఆచార్యముఖేన అహం కారయిష్యే సర్వం శ్రీనివాసార్పణమస్తు. ओम नमो वेंकटेशाय। सप्त पर्वतों के पार तिरुमला पर्वत पर विराजित भगवान श्री वेंकटेश्वर स्वामी बालाजी की जय हो। परमपिता महाविष्णु के अवतार परब्रह्म श्री वेंकटेश्वर स्वामी बालाजी का यह शुभ विवाह महोत्सव हम देख रहे हैं तिरुमला के पावन पर्वत से सीधा प्रसारण द्वारा। ये सब दंपति गण इस परम पवित्र विवाह महोत्सव का दर्शन करने बैठे हुए हैं। माता श्रीदेवी एवं माता भूदेवी के साथ भगवान वेंकटेश्वर स्वामी का यह परम पवित्र परिणयोत्सव प्रति दिवस दोपहर 12 बजे तिरुमला के पावन पर्वत पर उनके पवित्र मंदिर आनंद निलयम में संपन्न किया जाता है। वैखानस आगमोक्त पद्धति के पवित्र श्लोकों के उच्चारण के मध्य भगवान का यह परिणयोत्सव संपन्न होता है। परम पिता श्री वेंकटेश्वर स्वामी बालाजी के इस परम पवित्र कल्याणोत्सव का दर्शन अत्यंत महिमामय पुण्यप्रद है। हेमाच्छादं स्फटिकसदृशं विद्युडोत्पत्तिभाजं दिव्यानाथङ्कुशपरिलसत्केतनं दण्डपाणिं वेदारावं ररुभगमहावाहनं दोश्चतुष्कं बिम्बीजन्तं विघनसमहं प्राप्तवन्तं भजामि। श्रौतस्मार्तादिकं कर्म निखिलं येन सूत्रितं तस्मै समस्तवेदार्थविधे विघनसे नमः। श्रुतिस्मृतिनदी पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्त्युदकं शुद्धं वन्दे श्रीविघनोर्णवं। भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन्ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवाननुमन्यतां प्राणानागम्याम्। ओम भूः भूर्भुवस्वरों श्री भगवदाज्ञया भगवत्कैङ्कर्यरूपं श्रीमन्नारायण प्रीत्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य शेषाचलक्षेत्रनिवासिनः श्री श्रीनिवासस्वामिनः प्रीत्यर्थं लोकक्षेमार्थं क्रियमाणस्वामिनः वैवाहिकोत्सवकर्माङ्गम् अद्य क्रियमाण सर्वकर्मसु सर्वोपकरणद्रव्यशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं शुद्धिपुण्याहवाचनं करिष्यन्। आदौ निर्विघ्नेन परिसमा अवाप्यर्थं विश्वक्सेनाराधनं करिष्ये तदङ्गकरकाराधनं करिष्ये। ॐ धारासु सप्तशुचमानशेषु सरस्सरित्सु परिपूरितेषु अपोभिगृह्णन् प्रतिपादयिष्ये गृणोमि धत्तागुं शुचिरगुं सुशर्मा इदमापः शिवा शिवतमाः शान्ताः शान्ततमाः शुभाः शुभतमाः पूताः पूततमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः। ॐ एते शतं वरुणये सहस्रं विघ्निगापाशा वितताः पुरुत्रां तेभ्यो न इन्द्रः विष्णुर्विश्वे देवा अमुञ्चन्तु मरुतस्वस्त्यां। करके पाञ्चभौतिकमावाहयामि जले सर्वतीर्थजलमावाहयामि वरुणमावाहयामि प्रचेतसमावाहयामि रक्ताम्बरमावाहयामि यादस्पतिमावाहयामि धारायां वायुमावाहयामि। कूर्चे सरस्वतीमावाहयामि, पुष्पे फुल्लमावाहयामि, अक्षते काश्यपमावाहयामि, तण्डुले रविमावाहयामि। आवाहित देवताभ्यो नमः। वरुणाग्रमः पुष्पेण आसनं प्रकल्पयामि। वरुणाग्रमः पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, पुण्यपुष्पैः पूजयामि। वरुणाग्रमः गुडोपहारं निवेदयामि, पानीयं समर्पयामि, ताम्बूलं समर्पयामि। वरुणाग्रमः सर्वोपचारान् समर्पयामि। सुप्रीतः सुप्रसन्नः वरदा भवतु। ओमाग्नेयो यस्मात् यजामहे त्वा विश्वे सदा त्वं महितो न शम्भो वैराजन्ते सुहृदन्निधत्ताम्। प्रैष्यामधीशो विबुधानामनादिः यामेशस्तान् धनितान् दधातु। पद्माकारमण्डले ॐ विश्वक्सेनमावाहयामि, शान्तमावाहयामि, हरमावाहयामि, अमितमावाहयामि, नित्यानभागिनमावाहयामि, तत्पत्नीं सूत्रवतीमावाहयामि, वामे जयामावाहयामि। सूत्रवती जया समेत श्री विश्वक्सेनाग्नमः पुष्पेण आसनं परिकल्पयामि। विश्वक्सेनाग्नमः पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, पुण्यपुष्पैः पूजयामि। विश्वक्सेनाग्नमः गुडोपहारं निवेदयामि, पानीयं समर्पयामि, ताम्बूलं समर्पयामि। विश्वक्सेनाग्नमः सर्वोपचारान् समर्पयामि। सुप्रीतः सुप्रसन्नः वरदा भवतु। भवद्भिरनुज्ञातः सुपुण्यं पुण्याहं वाचगिष्ये वाच्यतां सुपुण्याहं करोमि। कुरुष्व स्वस्ति सुप्रोक्षितमस्तु। प्रजापतिप्रियतां प्रियतां भगवान् प्रजापतिः। शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वा ईतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वा धीतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वा धीतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। अतो देवा अवन्तु नो गतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः। इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समोढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः। ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति गतो व्रतानि पस्पशे। इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः। दिवीव चक्षुराततं तद्विप्रासो विपञ्जवो जाग्रवागुं सस्समिन्धते। विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्तुरस्य द्रविणोदा सुनरस्य प्रियं सते। द्रविणोदा वीरवती मिषन्नो द्रविणोदा रासते दीर्घमायुः। भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्गजत्राः। स्त्रीरङ्गैस्तुष्टवागुं सस्तनोभिर्वियशेम देवहितं यदायुः। शतमिन्नु शरदो अन्तिदेवा यत्रानश्चक्राजरसं तनूनाम्। पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीर्षुता गुर्गन्तोः। अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः। विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्। यत्पुण्यन्नक्षत्रं तद्वत्कुरुवीतो भव्युषं। यदा वै सूर्य उदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत्। यत्र जगन्यं पश्येत् तावति कुर्वीत यत्कारी स्यात्। पुण्याः एव कुरुते। ॐ भूः श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं सर्वत्र प्रोक्षणार्थं क्रियमाणं पुण्याः भगवत्यजनकर्मणि पुण्याहं भवन्तो ब्रुवन्तो। पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ब्रुवन्तो। पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ब्रुवन्तो। पुण्याहं कर्मणोऽस्तु। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ भूः श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं सर्वत्र प्रोक्षणार्थं क्रियमाणं पुण्याः भगवत्यजनकर्मणि पुण्याहं स्वस्तिं भवन्तो ब्रुवन्तो। कर्मणे स्वस्ति स्वस्तिं भवन्तो ब्रुवन्तो। कर्मणे स्वस्ति स्वस्तिं भवन्तो ब्रुवन्तो। कर्मणे स्वस्ति। रुध्यास्म हव्यैर्नमसोपसत्यां मित्रं देवं मित्रधेगिन्नोऽस्तु। अनुराधान् हविषा वर्धयन्तः श्रुतं जीवेम शरदः सवीराः। ॐ भूः श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवत्यजनकर्मणि पुण्याहं वृद्धिं भवन्तो ब्रुवन्तो। कर्म रुध्यतां वृद्धिं भवन्तो ब्रुवन्तो। कर्म रुध्यतां वृद्धिं भवन्तो ब्रुवन्तो। कर्म रुध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः। आपोहिष्ठामयो भवस्तान ऊर्जे दधातनां महेरणागचक्षुषे यो वश्वतमौरसस्तस्य भाजयते हनः सुधीर्यममातरः तस्मा अरङ्गमामभोगस्य क्षया गजन्मधाम् आपोदनगथाचनः। ओम पवमानस्वच्चनः पवित्रेण विचर्षणिः यप्पोता सपुनातु मां पुनन्तु मा देवजनाः पुनन्तु मनबोधियां पुनन्तु विश्व आगवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मां शुक्रेण देवदीप्यते अग्ने क्रत्वा क्रतुगुम्रणो यत्ते पवित्रमर्चिषि अग्ने विदधमन्तरां ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवे पुनति देव्यागात् यस्यै बक्वीस्तनवो वीतपृष्ठाः तया मदन्तः सधमात्येषु वयग्स्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने श्रोमयो भूः द्यावा पृथिवी पगसापगोभिः ऋतावरीग्निगे मा पुनीतां बृहद्भिः सवितस्तृभिः वरसिष्ठैर्देव मन्मभिः अग्ने दक्षैः पुनाहि मां येन देवा अपुनतां येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषभिः संभृतकं रसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिरमधोदकं पावमानी स्वश्चगनीः सुदुघाहि कृतश्च्युतः ऋषभिः संभृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोत्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मां जातवेदामूर्जयन्त्या पुनातु तच्छंयोरावृणीमहे गातुं यज्ञायां गातुं यज्ञपतके दैवी स्वस्तिरस्तुरः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु त्रिपदे शं चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। प्राच्यां दिशि देवार्पितो मार्जयन्तां दक्षिणागां दिशमासा पितरो मार्जयन्तां प्रतीच्यां दिशि गृहा पशवो मार्जयन्तां उदीच्यां दिश्काप ओषधयो वनस्पतयो मार्जयन्तामूर्ध्वागां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्तामधोधराधरीर्नागेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयानात्मा गुहायान् निहितोऽस्य जन्तोः तमक्रतुं पश्यति धातु प्रसादान् महिमानमीशं सप्त प्राणाः प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त जिह्वाः सप्त इमे लोका एषु चरन्ति प्राणा गुहाशयां निहिताः सप्त सप्त अतः समुद्राग्रगश्च सर्वेऽस्मात् स्यन्धन्ते सिन्धवः सर्वरूपाः अतश्च विश्वा ओषधयो रसाश्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां वरुणाग्रमः विश्वक्सेनाग्रमः पुनः पात्यर्घ्याचमनं समर्पयामि वरुणाग्रमः विश्वक्सेनाग्रमः सर्वोपचारान् समर्पयामि यथा सुखमधास्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च। भगवान वेंकटेश्वर स्वामी बालाजी की यह कल्याणोत्सव संपन्न किया जा रहा है वैखानस आगमोक्त पद्धति के अनुसार। अभी अभी विश्वक्सेन महाराज की पूजा एवं वरुण देव की पूजा संपन्न हुई है। विश्वक्सेन भगवान श्री वेंकटेश्वर स्वामी बालाजी के सर्वसेनाध्यक्ष हैं। उनके किसी भी उत्सव में वे ही निरीक्षण एवं सुरक्षा का दायित्व संभालते हैं। उसी प्रकार से वरुण देव की भी पूजा की गई क्योंकि वे जल देवता हैं और उनसे प्रार्थना की गई सभी सृष्टि के पवित्र नदियों के जल के आह्वान की। इस प्रकार यह दोनों भगवानों की पूजा होने के पश्चात अब यह परम पवित्र अंकुरार्पण का कार्य संपन्न किया जा रहा है। इसमें मिट्टी के पात्रों में नौ धान्यों को डाल करके अंकुरण के लिए रखा जाता है। उसी पवित्र जल को सिंचित किया जाता है। इसमें तुलसी पत्र एवं पुष्प आदि से इसे आच्छादित किया जाता है। अंकुरार्पण अति महत्वपूर्ण एवं पवित्र कैंकर्य है और सबसे बड़ी बात यह है कि अनिवार्य है। किसी भी देवी उत्सव को अंकुरार्पण के द्वारा ही दैवी उत्सव का पद प्राप्त होता है, अन्यथा अंकुरार्पण नहीं किया गया तो वह देवी उत्सव नहीं रहता, वह प्रेताविष्ट हो जाता है। इसलिए अत्यधिक अनिवार्य है यह अंकुरार्पण। ये देखिए, नवधान्यों को डाला जा रहा है, नवधान्यों के बीजों को, और उन मिट्टी के पात्रों में उन्हें अंकुरण के लिए रखा जा रहा है, जल सिंचित किया जा रहा है। इस परम पवित्र अंकुरार्पण को अत्यधिक ही महत्वपूर्ण एवं अनिवार्य माना जाता है तथा भविष्य के घटनाओं का भी आंकलन इस अंकुरण के अनुसार निर्धारित होता है। अंकुरण अच्छे से हो तो समस्याएं नहीं आएंगी, देश, समाज, प्रदेश, परिवार इत्यादि में। लेकिन यदि अंकुरण में समस्या आती है, अंकुरण ठीक से नहीं होता है, उल्टा होता है या फिर काला पड़ जाता है, इस प्रकार से समस्या यदि आएगी तो फिर प्राकृतिक, सामाजिक, राजनीतिक इत्यादि घटनाएं भी समस्याग्रस्त हो जाती हैं। इसलिए यह अंकुरार्पण अत्यधिक ही महत्वपूर्ण एवं महिमामय माना गया है। भगवान का यह कैंकर्य अति अनिवार्य एवं उत्सव का शुभारंभ ही है। इसके पश्चात भगवान को अब रक्षाबंधनम बांधा जाएगा। वर के रूप में भगवान का सुमधुर सर्वमंगल स्वरूप हमें दर्शन दे रहे हैं भगवान मलयप्पा स्वामी, और दोनों माताएं वधुएं हैं, उभय देवियां, माता श्रीदेवी एवं माता भूदेवी। इनका शुभ विवाह महोत्सव, जिसे कि हम कल्याणोत्सव कहते हैं, प्रत्यक्ष प्रसारण द्वारा। ओम शुचि वोहव्यामृतशुचीनागं शुचिकुम्भनां यत्फरकं शुचिभ्यः ऋतेन सत्यमृतसाप आगन्तु च जन्मानः शुचयः पावकाः। ओम शन्नो निधत्तां तपसो जिहत्तां स्वयंभुरग्रे मृतगे मृतागां। ओम शेषमावाहयामि, सहस्रशीर्षमावाहयामि, अनन्तमावाहयामि, नागराजमावाहयामि। शेषाय नमः इदमासनं, शेषाय नमः पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, पुण्यपुष्पैः पूजयामि। शेषाय नमः गुडोपहारं निवेदयामि, पानीयं समर्पयामि, ताम्बूलं समर्पयामि। शेषाय नमः सर्वोपचारान् समर्पयामि। सुप्रीतः सुप्रसन्नः वरदा भवतु। ओम स्वस्ति नो विमीतामश्विना भगः स्वस्ति देव्यतिर्नर्वणः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायुमुपप्रवामहै सोमं स्वस्ति भुवनस्य गस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अत्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवा अवन्तृभवः स्वस्तये स्वस्ति नो रुद्रः पात्वं हसः स्वस्ति मित्रा वरुणा स्वस्ति पथ्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अतिते कृधि स्वस्ति पन्था मनुचरेम सूर्या चन्द्रमसा विव पुनर्ददताघ्नता जानता सङ्गमेमहि स्वस्त्यगनं तार्क्ष्यमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रसखं समत्स्व बृहत्यशो नावमिवारुहे माम् अम्हो मुचमाङ्गिरसङ्गगं च स्वस्त्यात्रेयं मनसा च तार्क्ष्यम् प्रगतपानिशरणं प्रपद्ये स्वस्ति सम्बाधेष्वभयन्नो अस्तु शुभगुं शुभम्। एषाय भगवान वेंकटेश्वर स्वामी बालाजी का यह परम पवित्र कल्याणोत्सव तिरुमला के पवित्र पर्वत से सीधा प्रसारण द्वारा हमको श्री वेंकटेश्वर भक्ति चैनल के माध्यम से दिखाया जा रहा है। इस चैनल का संचालन करती है तिरुमला तिरुपति देवस्थानम TTD। आपको पुण्य दर्शन लाभ प्रदान करने के लिए यह प्रसारण अत्यंत ही महत्वपूर्ण है। भगवान का यह दुर्लभ कल्याणोत्सव लगभग 1 घंटे का हमें पूर्ण श्रद्धा, आस्था, विश्वास के साथ, निष्ठा के साथ, कृतज्ञ भाव से समर्पित होकर के देखना होगा, तभी हमारा जीवन धन्य हो सकता है। और कहा जाता है, भक्तों का विश्वास है कि इस दर्शन से अगर हम पूर्ण भक्ति श्रद्धा विश्वास के साथ देखें तो इस दर्शन कल्याणोत्सव के दर्शन से हमारी 21 पीढ़ियों का कल्याण हो जाता है। हमसे पहले जो 10 पीढ़ियां गुजर चुकी हैं उनका, वे किसी भी योनि में हो, हमारे पूर्वज जो 10 पीढ़ी पहले थे उनका कल्याण हो जाएगा और आने वाली 10 पीढ़ियों का कल्याण पहले ही हो जाएगा। अग्रिम और वर्तमान में हम जो जिस पीढ़ी में है वो पूरी पीढ़ी तर जाएगी। इतना पवित्र माना गया है यह कल्याणोत्सव। यह कल्याणोत्सव 600 वर्षों पहले 15वीं शताब्दी में श्री अन्नमाचार्य ताल्लपाका अन्नमाचार्य हरिसंकीर्तनाचार्य भगवान वेंकटेश्वर स्वामी के अनन्य निष्काम भक्त थे और उन्होंने हजारों संकीर्तनों की रचना करके भगवान के प्रति अपनी भक्ति को प्रकट किया था। आज भी TTD ने उनके हजारों कीर्तनों को ताम्रपत्रों में सुरक्षित रखा है। भगवान के प्रति उनके भक्त की यह धरोहर आज भी हमें यहाँ पर सुरक्षित रखी हुई दिखाई पड़ती है। भगवान सदैव ही कृपालु हैं, वे अपने भक्त को हमेशा तार देते हैं। परम पिता श्री वेंकटेश्वर स्वामी बालाजी सदा ही हम सब का कल्याण करने के लिए तत्पर रहते हैं। यह परिणय लीला भगवान की, इसके हम श्रद्धा से पूर्ण विश्वास निष्ठा आस्था के साथ इसका दर्शन करें, तब हमारा जीवन सफल हो जाएगा। इस दुर्लभ अवसर का अवश्य लाभ लेना चाहिए हमें। भगवान के चरणों में पूर्ण कृतज्ञता से समर्पित हो जाएं, तब हमारे ये भव बंधन से हमें मुक्ति मिल जाएगी। ये इस 84 लाख योनियों के चक्र से हम विमुक्त हो जाएंगे। हम अपनी आत्मा को धन्य करना चाहते हैं, क्योंकि हमारी आत्मा परमात्मा का अंश है। हम भगवान के ही शक्ति हैं। अगर ये सोचा जाए तो एक रोमांच हो जाता है। परम पिता सर्वशक्तिमान, सर्व सामर्थ्यवान, सर्व अंतर्यामी, सर्वव्याप्त भगवान के ही हम अंश हैं, उनकी शक्ति है। ये देखिए, रक्षाबंधन अभी भगवान को बांधा जा रहा है। वर रूप में उनके दर्शन करें। सर्वमंगल स्वरूप है भगवान का, प्रणाम करें उनके चरणों में। किसी भी वैदिक विवाह में जैसे वर और वधू को रक्षाबंधनम बांधा जाता है, वैसे ही भगवान को भी यहाँ पर रक्षाबंधनम बांधा गया। यद्यपि भगवान को किसी रक्षा की आवश्यकता नहीं है, ये हम अपने आनंद के लिए हम इसको संपन्न कर रहे हैं और भगवान के आशीर्वाद की आकांक्षा से। भगवान तो स्वयं सबको रक्षा देने वाले हैं। परम पिता, उनका आशीर्वाद सदा हम सब पर बना रहे, यही हमारी आकांक्षा है। दोनों माताओं को भी अब रक्षाबंधनम बांधा जा रहा है। दोनों माताएं वधुएं हैं हमारी। आज के इस विवाह में प्रतिदिन होता है यह विवाह दोपहर 12 बजे। नित्य कल्याण चक्रवर्ती माने जाते हैं भगवान, इसीलिए भगवान का यह सर्व मंगल स्वरूप हमारे हृदय में हमेशा हमेशा के लिए प्रतिष्ठित हो जाए, यही हमारी अभ्यर्थना होनी चाहिए, यही हमारा मंशा होनी चाहिए। अन्यथा और कोई लाभ नहीं मिलेगा। अगर मन से, मन एव मनुष्यानाम कारणम बंध मोक्षयो, मन यदि हमारा पूर्णतः भगवान के प्रति समर्पित है तो हमारी हर आकांक्षा पूर्ण हो जाएगी। और एक ही आकांक्षा, एक ही कामना हमारे मन में हो तो श्रेष्ठ है, वह है भगवान के सानिध्य की, उनके आशीर्वाद की, उनके कृपा की आकांक्षा। क्योंकि भगवान द्वारा प्रदत्त वह दिव्य आनंद, स्वर्ग के अनंत स्वर्गों के आनंद से भी ज़्यादा आनंदित कर देगा। ये देखिए, रक्षाबंधन माता श्रीदेवी को बांधा जा रहा है। माता श्रीदेवी महालक्ष्मी की अवतार भार्गव गोत्र में उत्तर फाल्गुन नक्षत्र के कन्या राशि में प्रकट हुई हैं। माता श्रीदेवी भगवान के वक्षस्थल निवासिनी है। सदा भगवान के वक्षस्थल में निवास करने वाली माता श्रीदेवी यानी कि महालक्ष्मी। भगवान वेंकटेश्वर स्वामी का विवाह दोनों उभय देवियों के साथ संपन्न हो रहा है। प्रतिदिन दोपहर 12 बजे होता है। नित्य कल्याण चक्रवर्ती माने जाते हैं भगवान, इसीलिए। अब यह दूसरा रक्षाबंधनम माता भूदेवी को बांधा जा रहा है। हमारी धरती माता भूदेवी कश्यप गोत्र में रेवती नक्षत्र के मीन लग्न में प्रकट हुई है। परम पिता के साथ विवाह भरद्वाज गोत्र में श्रवण नक्षत्र के मकर राशि में प्रकट हुए हैं परमात्मा हमारे भगवान श्री वेंकटेश्वर बालाजी। यद्यपि सभी गोत्र नक्षत्र राशियों के अधिपति वे स्वयं ही हैं, कण कण में व्याप्त है भगवान। उनका यह मंगल स्वरूप दर्शन करें। अर्चक स्वामी को भी रक्षाबंधन बांध दिया गया है, जिससे कि वे भगवान के इस परम पवित्र कल्याणोत्सव का निर्वहन पूर्ण आस्था के साथ कर सकें। भगवान का आशीर्वाद उन पर बना रहे, उन्हें कोई बाधा न हो। यह इसलिए यह रक्षाबंधन भगवान की ओर से उनको बांधा गया है। अब अग्नि प्रतिष्ठापन का कार्य होगा। अग्निदेव को साक्षी मान करके औपासनाग्निकुण्डे आघार कर्म करिष्ये एतोन्विन्द्रमित्यग्नालयं प्रोक्ष्याम् एतोन्विन्द्रं स्तवां शुद्धं शुद्धेन साम्नां शुद्धैरुक्थैर्वा वृद्ध्वांसं शुद्ध आशीर्वान् ममत्तु मगिदेवात्र विनमागजन्तां मय्याशीरस्तु मगिदेवहूतिः दैव्या होतारा परिषन्त पूर्वेरिष्टास्याम तनुवासवीराः मक्के हव्याकूतिः सत्या मनसो मे अस्तु उत्थन्यमानमस्या अमेध्यमपपाप्मानं यजमानस्य हन्तु शिवानः सन्तु प्रतितश्च दस्रश्चन्नो माता पृथिवीतोकसाताम् जातवेदो भवनस्य रेतयः सञ्च तपसो गच्छ निष्कते अग्निमश्वत्थादिहव्यवाहगं शमी गर्भात्यनगन्यो मयो भूः उपावरोह जातवेदः पुनस्त्वं देवेभ्यो हव्यं वहनः प्रजानन् आगि प्रजागं मृगिमस्मासु धेक्तिदस्रोदीदिहिनो दुरोणे कर्मणेवां देवेभ्यश्च केयम् अतितेन मन्यस्वाम् अनुमतेन मन्यस्वाम् सरस्वतेन मन्यस्वाम् देवसवितः तत्सवितुर्वरे निगम्भर्को देवस्य धीमहि धियो यो न प्रचोदयात् ब्रह्मजज्ञानं प्रथमं पुरस्तात् विषेमतः सुरुचो वेन आवहं स बुद्धिका उपमा अस्य विष्ठास्यतश्च गौरमसतश्च विवहम् ॐ ब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः। इदमासनं सोमोधैरगं सोमो अर्वन्तमाशुगं सोमो वीरं कर्मण्यं दधातु साधन्यं विदत्यगं सभेगं पितुश्रवणं यो ददासु तस्मै। ॐ सोममावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमाय नमः। इदमासनं ब्रह्मणे नमः सोमाय नमः। सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्तयत्वं नागस्य पृष्ठे गतमानोऽस्तु सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमि यज्ञं यजमानं च देहि। ॐ प्रोक्षां दिवे त्वाम् अन्तरिक्षागत्वां पृथिव्यै त्वां पोषागत्वां उभाभ्यां देवसवितः प्रहरेम भीतके पोषाते ग्रन्थिं विष्कतम् आदित्यव्यञ्जनमसीम् ऊर्णामृतसन्त्वास्तुनामि स्वादस्थं देवेभ्यः विष्णोस्तुपासीं दक्षिणतो विष्णोस्तुपासीं उत्तरतपदीच्छिकैर्युञ्जनमसि विष्णोस्तुपासीं पश्चिमतः सौधत्तां देवेभ्यो विष्णोस्तुपासीं। श्रुतासि घृतासि ध्रुवासि तारुणासि वानस्पत्योऽसि देवेभ्यः शुन्धस्वां पृथिव्यापो गृहीष्यामि को वो गृह्णातु स वो गृह्णातु कस्मै वो गृह्णामि तस्मै वो गृह्णामि पोषागवः अनया पृथिव्यापो गृहीष्यामि प्रणितिपात्रयोः ब्रह्माणमावाहयामि सोममावाहयामि ब्रह्मन्नवप्रणेष्यामि सोमावप्रणेष्यामि यजमानवाचं यच्छां प्रणययज्ञं देवतावर्धयत्वं नागस्य पृष्ठे यजमानोऽस्तु सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रैमयि यज्ञे यजमानं च देहि ॐ प्रणयां को वो गिनक्ति स वो गिनक्तु संविशन्तां दैवीर्विषपात्राणि देवयज्ञागीं दक्षिणप्रणिधौ ब्राह्मेण तीर्थेनां ॐ प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि उत्तरप्रणिधौ अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुत आवाहयामि रुद्राणावाहयामि अपौपस्पृश्यां ॐ श्रीविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनमावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवत सोममावाहयामि औपासनेज्ञमावाहयामि यज्ञदेवत विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यपात्रें प्रजापतये जुष्टनिर्वपामि इन्द्राय जुष्टनिर्वपामि वसुभ्यो जुष्टनिर्वपामि मरुद्भ्यो जुष्टनिर्वपामि रुद्रेभ्यो जुष्टनिर्वपामि अपमुपस्पृश्यां ॐ श्रीविष्णवे जुष्टं निर्वपामि सर्वदेवेभ्यो जुष्टं निर्वपामि आज्यं तृप्यधिष्ठयामि चरुं तृप्यधिष्ठयामि अग्नेर्ज्योतिरसीम् अग्नेर्ज्योतिरसीं समिदसि स्वाहा अमृतमसि वारुणमसीम् अन्तरितकं रक्षोऽन्तरिता अराधकः प्रत्युष्टकं रक्ष प्रत्युष्ट अराधकः चित्पतिस्त्वा पुनः त्वच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा वाक्पतिस्त्वा पुनः त्वच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा देवस्त्वा सविता पुनः त्वच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य देवहि धिगो यो न प्रचोदयात् करसम्पूर्णा समिधो गृहीत्वा मूलाग्राभ्यां घृतस्पर्शयित्वा अभ्यर्च्याम् अक्षताम् आज्यां चरुभिः ओमिन्द्राय नमः अग्नये नमः यमाय नमः निरुदगे नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोदसे नमः अजिराप्रभवे नमः वैश्वानराय नमः मर्यादसे नमः पंक्तिरादसे नमः विसर्पिणे नमः अग्निपुरुषाय नमः अदितेन मन्यस्वाम् अनुमतेन मन्यस्वाम् सरस्वतेन मन्यस्वाम् देवसविधप्रसुवाम् ॐ षष्टिशतसहस्रान्यगतमक्षयमर्पितमानगाम् अगन्तगत्म आत्मा जातवेदस्तेनेत्यस्ववर्धस्वतेऽर्थवर्धयतास्मान् प्रतगा पशुभिर्ब्रह्मवर्चसेनान्नात्येन समेधय स्वाहा। वायव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्या ईशानान्तमिन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा वसुभ्यः स्वाहा मरुद्भ्यः स्वाहा रुद्रेभ्यः स्वाहा अपवुपस्पृश्याम् ॐ श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्यः स्वाहा अश्वेभ्यः स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासनेज्ञाय स्वाहा यज्ञदेवत विश्वेभ्यो देवेभ्यः स्वाहा सर्वदेवेभ्यः स्वाहा द्रव्याभिगार्ग्याम् ॐ भू स्वाहा ॐ भुवः स्वाहा ॐ सुवः स्वाहा ॐ भूर्भुवः सुवः स्वाहा अदितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसविधप्रासावीः ॐ भूः श्री श्रीवासस्वामिनः वैवाहिकोत्सवकर्माङ्गम् औपासनाग्नौ कृताम् आघारान्ते सर्वदोषप्रागश्चित्तार्थम् अतो देवादिवैष्णवाहुतिर्होष्के अदितेन मन्यस्वाम् अनुमतेन मन्यस्वाम् सरस्वतेन मन्यस्वाम् देवसविधप्रसुवाम् ॐ अतो देवा अवन्तु नो गतो विष्णुर्विचक्रमे पृथिव्याः सप्तधाम विस्वाहा इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समोढमस्य भागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पुष्कतगतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा स्वाहा। तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरगः दिवेव चक्षुराददग् स्वाहा तद्विप्रासो विपन्यवो जाक्रवागुं सस्समिन्धते विष्णोर्यत्परमं पदग् स्वाहा ॐ भूस्वाहा ॐ भव स्वाहा ॐ सुभ स्वाहा ॐ भूर्भवः सुभ स्वाहा अधितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसवितः प्रासावीः। దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే. కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొఖాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గక్కన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నన కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే. నగవులు నగుకొంటా నంటున లేచి కూచుండి కొగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగుకుంటా నంటున లేచి కూచుండి పొగి కురులు దిద్దేరు ఒకరొకరు గగనద్దాలు చూపరి తతితో బాగాలీయరే గగనద్దాలు చూపరి తతితో బాగాలీయరే మొగరుదేర కస్తూరి ఉండలీయరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి పువ్వులీయరే. మధ్యమాం అస్మదాచార్యపర్యంతాం వందే గురుపరంపరాం. अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्या परिमितशक्त्या भ्रियमाणस्य महाजलौघस्य मध्ये परिभ्रममानानामनेककोटिब्रह्माण्डानामेकतमे पृथिव्यप्तेजो वागव्याकाशहङ्कार महदव्यक्ताख्य सप्तावरणैरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्ताष्टदिग्गजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानामूर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानामधो भागे महानालायमानस्य वनिराजस्य शेषस्य सहस्रफनामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्याम् अष्टदिग्दन्ति शुण्डादण्डोत्तम्भिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवतीति अष्टदेवपुरी विराजिते इन्द्राग्नियमनिरतिवर्णवायु कुबेर ईशानाख्याष्टलोकपालक परिपालिते लोका लोकाचलवलयिते लवनेक्षु सुरासर्पिरदधि सप्तार्णव परिवृते जम्बोप्लक्ष कुशक्रौञ्च शाकशाल्मलिपुष्कराख्यां सप्तद्वीपद्वीपिते महेन्द्रमलय सख्य सुक्तिमदृक्षवद्विन्ध्य पारिगात्राख्यां सप्तकुलपर्वत विराजिते भारत किं पुरुष हरीलावृत भद्राश्वकेतुमाल हिरण्यकरमणक कुरुवर्षाख्यां नववर्षाणां मध्ये भरतवर्षे भरतखण्डे महासरोरुहाकार 50 कोटियोजन विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ती कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे मेरोर्दक्षिणदिग्भागे श्री आदिवराहक्षेत्रे वेङ्कटाचले मम अनेक जन्मसु इह जन्मनि च एतत् क्षणपर्यन्तं बाल्ययौवन कौमारवार्धकेषु रहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्थं दशपूर्वेषां दशापरेषां मद्वंश्यानां मातृवंश्यानां सर्वेषां पितॄणां श्रीहरिलोके निवाससिद्ध्यर्थं त्रिगुणीकृत अग्निष्टोम अतिरात्राप्तोर्याम सान्तपनवाजपेय पौण्डरीक अश्वमेधादि शतक्रतुपुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्विध मोक्ष फलसिद्ध्यर्थं श्रीलक्ष्मीनारायण प्रीत्यर्थं श्रीविखनो मुनीन्द्र मतानुसारिभिः भृग्वादिभिः मन्वादिभिः वसिष्ठादिभिः दिव्य महर्षिभिः उक्त गृह्य धर्मशास्त्र पुराण इतिहास प्रतिपादितां कन्यादानकल्पोक्त सकल फलावाप्त्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटि ब्रह्माण्डनायकस्य अनन्तकल्याणगुणगण गाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य सुदर्शन पाञ्चजन्य कौमोदकी नन्दक शारङ्गादि पञ्चायुधधरस्य कोटिसूर्यप्रकाशस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस भगवच्छास्त्र प्रकारेण आङ्गीरस बारहस्पत्य भारद्वाज त्रिगारुषेक प्रवरान्वित भारद्वाज स गोत्रोद्भवस्य पञ्चविध व्यूह विभेदेन प्रवर्धमानस्य परतत्त्व विभव व्यूह अन्तर्यामि अर्चावतार स्वरूपस्य श्रीमहाविष्णोः परब्रह्मणोन्नत्रे आङ्गीरस बारहस्पत्य भारद्वाज त्रिगारुषेक प्रवरान्वित भारद्वाज स गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थितिलय कारणभूतस्य श्रीमहाविष्णोः परवासुदेव शर्मणः पौत्राय आङ्गीरस बारहस्पत्य भारद्वाज त्रयारुषेक प्रवरान्वित भारद्वाज स गोत्रोद्भवस्य समस्त देवता निकुटमकुटमणिगण विजृम्भित पादारविन्दस्य अर्चावतार रूप भगवत प्रद्युम्नावतारस्य श्रीमहाविष्णोः आदिनारायण शर्मणः पुत्राय। आङ्गीरस भारहस्पत्य भारत्वादत्रगारशेषप्रवरान्वितां भारद्वाजसगोत्रोद्भवायां भक्तलोकपरिपालनायां किरीटहारकेयूरां दिव्याभरणभूषितायां दिव्यकौस्तुभालङ्कृतायां दिव्यपीताम्बरधरायां दिव्यमाल्याभिशोभितायां प्रपन्नपारिजातायां निजावतारायां स्वर्णगरुडवाहनारूढायाम् अचिन्त्याद्भुतनित्ययौवनां स्वभावलावण्यतेजो रत्नाकरायाम् अखिलशाखात्यायिनोम् अखिललोकपवित्रायां श्रवणनक्षत्रे मकरराशौ जातायां श्री श्रीनिवासस्वामि परब्रह्मणे वरायाम् ऋग्यजुस्सामाधर्वण सकलवेदाध्यायिनीं भार्गवच्यवन आप्नुवान और्ववेदल पञ्चारुषेक प्रवरान्वितां भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं सकलसुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीम् आनन्दगुणात्मिकां मूलप्रकृतिरूपाम् उत्तरफल्गुनी नक्षत्रे कन्याराशौ जातां भृगोः सङ्कल्पतनयां भार्गवीं श्रीदेवी नाम्नीं कन्यां वृणीमहे वृणीत्वं दास्यामि। ऋग्यजुस्सामाधर्वण सकलवेदाध्यायिनीं काश्यप आवत्सारिणी ध्रुवत्रिगारुषेक प्रवरान्वितां काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सकलसुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीम् अत्यन्त सौन्दर्यवतीं बहुश्यामलाङ्गीं रेवती नक्षत्रे मीनराशौ जातां कश्यप प्रजापते सङ्कल्पतनयाम् इमां भूदेवी नाम्नीं कन्यां वृणीमहे वृणीत्वं दास्यामि। कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजगेशयां कन्यां सरङ्कृतां साध्वीं सुशीलागसुमेधसे प्रगतोऽहं प्रगच्छामि धर्मकामार्थसिद्धये विश्वम्भराः सर्वभूताः साक्षिणः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः। कन्यादानमुहूर्तः सुमुहूर्तो अस्तु सुप्रतिष्ठितमस्तु। ओम नमो वेंकटेशाय। परब्रह्म श्री वेंकटेश्वर स्वामी बालाजी के इस शुभ विवाह का हम दर्शन कर रहे हैं। हमारे करोड़ों जन्मों के पुण्यों का फल है। आइए हम सब भगवान के चरणों में नतमस्तक होकर दीनहीन बनकर कृतज्ञ भाव से उनके प्रति समर्पित हो जाएं। यही केवल एक मार्ग है। अहंकार को त्याग करके, सभी कर्मों को त्याग करके केवल ईश्वर के प्रति अपनी निष्ठा, आस्था, विश्वास, भक्ति को प्रदर्शित करें। तभी जो है भगवान हमें सब कुछ देने को तत्पर हैं। बिन मांगे पूरे सुख, कल्याण, आनंद सब प्राप्त हो जाएंगे। लेकिन हमें तब पता चलेगा कि भगवान का आशीर्वाद सभी सुखों से, अनंत स्वर्ग सुखों से भी बहुत ही ज़्यादा आनंदमय है। भगवान का दिव्य आनंद अनंत है। उसका प्रतिक्षण हमें आनंद ही आनंद में सरोबार कर देगा। परमात्मा स्वयं आनंद के स्रोत हैं। परमात्मा का दूसरा नाम है आनंद। परमात्मा में आनंद है ऐसा नहीं है, भगवान ही आनंद है। पर्यायवाची है आनंद उनका। और हमें चाहिए आनंद। हम जब से पैदा हुए, माँ के पेट से आए, तब से ही हम आनंद के तलाश में हैं। हमारे जीवन का उद्देश्य ही है आनंद प्राप्त करना। प्रतिक्षण प्रति कण में हम आनंद ही आनंद ढूंढते हैं। हम एक क्षण के लिए भी दुख नहीं चाहते और हम आनंद के लिए ही दौड़ते रहे जीवन भर, क्योंकि हम आनंद के अंश हैं, परमात्मा के अंश हैं, परम पवित्र परमात्मा के अंश हैं। और अंश अपने अंशी की ओर ही आकर्षित होता है। जैसे सभी नदियों का जो लक्ष्य होता है वह समुद्र तक पहुंचना होता है। अग्नि को आप जलाइए, लपटें ऊपर की ओर जाएंगी सूर्य की तरफ, क्योंकि सूर्य उसका अंश ही है। मिट्टी हाथ में रखकर आप छोड़ दीजिए और धरती की ओर चली जाएगी, क्योंकि मिट्टी धरती का अंश है। इसी प्रकार से ये जो भगवान के प्रति हमारी निष्ठा है, आस्था है, यह एक अंश का अंशी के प्रति ही है। लेकिन यहाँ पर एक समस्या यह आ जाती है कि भगवान की एक और शक्ति है, वह है माया। ये प्रकृति, ये सूर्य, चंद्र, आकाश, नदी, नाले, धन, संपत्ति, प्रतिष्ठा और यहाँ तक कि हमारा मन भी माया है, माया का ही स्वरूप है। केवल आत्मा ही भगवान का अंश है और हम सब इसी माया के अधीन हो गए हैं। और यह भी भगवान की ही शक्ति है, माया भी। भगवान यह देखते रहते हैं कि ये मेरी माया शक्ति के अधीन तो नहीं है। और अधिकांश आत्माएं माया के ही अधीन है, मायाधीन है हम। और भगवान मायापति हैं। मायापति की अभ्यर्थना करके ही हम मायातीत हो सकते हैं, मायाधीन से मायातीत। अनेक महापुरुषों ने, अनेक भक्तों ने, महानुभावों ने भगवान के प्रति पूर्णतः समर्पण भाव करके अपना जीवन समर्पित कर दिया भगवान की भक्ति में, और वे मायातीत हो भी गए। भगवान ने उन्हें अपने शरण में ले लिया और उन्हें सब कुछ प्रदान कर दिया। वे सदा सदा के लिए आनंदित हो गए, भगवान के लोक में पहुंच गए। जब भी भगवान का अवतार होता है तो भगवान चाहते हैं तो वे भी भगवान के साथ आते हैं और उन्हें माया कभी छू नहीं सकती। हम सब तो क्रोध, लोभ, मोह, माया के चक्र में फंसे हुए हैं। माँ बाप, भाई बहन, पिता, पति पत्नी, संतान, धन, प्रतिष्ठा, संपत्ति, ओहदा, शरीर, इन सब के माया मोह में फंस करके हम प्रताड़ित होते चले जा रहे हैं। जन्मों जन्मों से हम जो है यहाँ पर भुगत रहे हैं, भटक रहे हैं आनंद की तलाश में, जबकि आनंद इन सब में है ही नहीं। केवल परम पिता की भक्ति में ही आनंद है। सदा से हम इस माया के अधीन ही रहे हैं, लेकिन हमें कई महापुरुषों ने समझाया भी। ॐ प्रजापतिः सोमगुं राजा नमसृजत तन्त्रयो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अतः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षणहेतुना कण्ठे बध्नामि सुभगे रक्षध्वं भुवनत्रयं श्रीदेव्यै नमः। माङ्गल्यधारणं करोमि। ॐ प्रजापतिः सोमगुं राजानमसृजत तन्त्रयो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अतः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षणहेतुना कण्ठे बध्नामि सुभगे रक्षध्वं भुवनत्रयं भूदेव्ये नमः। माङ्गल्यधारणं करोमि। माङ्गल्यधारणमुहूर्तः सुमुहूर्तो अस्तु, सुप्रतिष्ठितमस्तु। ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీవేళ అట్టే లక్ష్మీనారాయణ యోగము. ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీవేళ అట్టే లక్ష్మీనారాయణ యోగము. అట్టే లక్ష్మీనారాయణ యోగము. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. వలుద చక్రవాకాలు వనితకు చాలు. వలుద చక్రవాకాలు వనితకు చాలు. సరస్వతేన మన్యస్వాం దేవసవిత ప్రసువాం. ఓం అగ్నిరేతు ప్రథమో దేవతానాగుంసోऽस्य ప్రజాం ముంచతమచ్చ పాశాత్ తదయగం రాజా వరుణో న మన్యతాం యథేయజ్ఞస్త్రీ పౌత్రమఘన్నరోధాత్ స్వాహా. ఇమామగ్నిస్త్రాగతాం గార్హపత్య ప్రజాం ముంచతమచ్చ పాశాత్ తదయగం రాజా వరుణో న మన్యతాం యథేయజ్ఞస్త్రీ పౌత్రమఘన్నరోధాత్ స్వాహా. ఇమామగ్నిస్త్రాగతాం గార్హపత్య ప్రజామస్కేన గతు దీర్ఘమాయుః అశోన్యోపస్థా జీవతామస్తు మాతా పౌత్రమానందమభిప్రపత్యతాం యక్ స్వాహా. చిత్తం చ స్వాహా, చిత్తిశ్చ స్వాహా, ఆకోతం చ స్వాహా, ఆకోతిశ్చ స్వాహా, విజ్ఞాతం చ స్వాహా, విజ్ఞానం చ స్వాహా, మనశ్చ స్వాహా, శక్వరీశ్చ స్వాహా, దర్శశ్చ స్వాహా, పూర్ణమాసశ్చ స్వాహా, బృహచ్చ స్వాహా, రథంతరం చ స్వాహా. ఓం భూ స్వాహా, ఓం భవ స్వాహా, భోగం శుభ స్వాహా, ఓం భోర్భవ స్వాహా. అదితేన్వమగ్రస్థాః అరుమతేన్వమగ్రస్థాః సరస్వతేన్వమగ్రస్థాః దేవసవిత ప్రాసావీః. ఓం భూః శ్రీ శ్రీనివాస స్వామినః వైవాహికోత్సవకర్మాంగం ఔపాసనాగ్నౌ లాజహోమం హోష్కే అదితేన మన్యస్వాం అనుమతేన మన్యస్వాం సరస్వతేన మన్యస్వాం దేవసవిత ప్రసువాం ఇమాన్ లాజానామిత్యభికార్యాం. ఓం ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం యం నార్యుపబ్రూతేగ్నో లాజానావపంతి. దీర్ఘాయురస్తు మే పతిరేధంతాం జ్ఞాతయో మమ స్వాహా. ఓం ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం యం నార్యుపబ్రూతేగ్నో లాజానావపంతి. దీర్ఘాయురస్తు మే పతిరేధంతాం జ్ఞాతయో మమ స్వాహా. ॐ इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् यं नार्युपब्रूतेऽग्नो लाजानावपन्ति। दीर्घादिरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा। ॐ भू स्वाहा ॐ भव स्वाहा ॐ सुभ स्वाहा ॐ भूर्भुवः सुभ स्वाहा। अदितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसविदप्रासावीः। ॐ भूः श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गम् औपासनाग्नौ कृतां सर्वहोमान्ते सर्वदोषप्रागश्चित्तार्थम् अतो देवाद वैष्णवाहुतेर्होष्के अदितेन मन्यस्वाम् अनुमतेन मन्यस्वां सरस्वतेन मन्यस्वां देवसविदप्रसुवाम्। ॐ अतो देवा अवन्तु नो गतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः स्वाहा। इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पाकं सुरे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा। विष्णोः कर्माणि पुष्कतगतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा स्वाहा। तद्विष्णोः परमं पदकं सदा पुष्कन्ति सूरगः दुवीव दक्षरातदग्ग स्वाहा। तद्विप्रासो विपन्यवो जाकृवागं सस्समिन्धते विष्णोर्यत्परमं पदग्ग स्वाहा। ॐ भू स्वाहा ॐ भव स्वाहा ॐ सुभ स्वाहा ॐ भूर्भुवः सुभ स्वाहा। अदितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसविदप्रासावीः। ॐ भूः श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गम् औपासनाग्नौ कर्म साद्गुण्यार्थम् उपरिष्टादन्तहोमं होष्के अदितेन मन्यस्वाम् अनुमतेन मन्यस्वां सरस्वतेन मन्यस्वा देवसविदप्रसुवाम्। ॐ यदस्य कर्मणोत्यरीरजं यत्त्वान्यो न मिहाकरम् अग्निष्टत्स्विष्टकृत्वित्वान् सर्वज्ञस्विष्टकं सुहृदं करोतु स्वाहा। अग्नगे स्विष्टकृते सुहृतहुताहुतीनां कामानागं समर्थगित्रे स्वाहा। अग्नगे स्वाहा अग्नये नादाग स्वाहा अग्नगे नपतगे स्वाहा प्रजापतगे स्वाहा इन्द्राग स्वाहा इष्टेभ्य स्वाहा वषडरिष्टेभ्य स्वाहा भेषजं दृष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौरार्थ्यै स्वाहा दैवेभ्य स्वाहा तनोभ्य स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा। येधोऽस्येदशीमहि स्वाहा समितसि तेजोऽसि तेजो मगिदेहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा वायोर्धीमहि प्राणान् मे पाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा। सप्तते अग्ने समेधः सप्त जिह्वाः सप्त ऋषयः सप्तधाम प्रगाणि सप्त होत्राः सप्तधात्वा गदन्ति सप्तगो नीराप्रणस्वां घृतेन स्वाहा। अग्निर्भुक्तग् स्वाहा वेदिर्भुक्तग् स्वाहा द्यौर्भुक्तग् स्वाहा पृथिवीभुक्तग् स्वाहा अग्निर्जीर्णग् स्वाहा वेदिर्जीर्णग् स्वाहा द्यौर्जीर्णग् स्वाहा पृथिवीजीर्णग् स्वाहा ओषधि वनस्पति गन्धर्वाप्सरसश्चैव जीर्णग् स्वाहा। ॐ मृतधानविद्वाननष्टभृतेन पूर्णमाहुतिं विवनधा प्रजापतये स्वाहा। आद्यशेषमिन्द्रागजुहोमि स्वाहा। अग्निस्तृप्यतो वेदिस्तृप्यतो द्यौस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्मात्यास्तृप्यन्तामतिदेन्वमग्रस्थाः अनुमदेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवदविदप्रासावीः आवाहिदेवताभ्योर्महायुधा समधास्थानं प्रवेशगामीम् अक्षतमक्षत्यै जुहोमीम् अक्षतमसिमामे क्षेष्ठाः प्राच्यां दक्षिणागां प्रतीच्याम् उदीच्याम् ऊर्ध्वागाम् अधरागां मार्जयन्ताम्। पश्चिमतः परधिवपनगां दक्षिणतः परधिवपनगाम् उत्तरतः परधिवपनगां पश्चिमतो विष्णोः सदनमसीं दक्षिणतो विष्णोः सदनमसीम् उत्तरतो विष्णोः सदनमसीं प्राच्यां विष्णोः सदनमसीं सर्वानन्यान् परिसमोह्यां कूर्चाश्चेति ग्रन्थिं विसृज्याम् अपौपस्पृश्याम् अद्भिप्रोक्ष्याम् आप्यागन्तामिति जुहोतीम् आप्यागन्तामाप ओषधयो मरुतां वृषदयस्थदिवं गच्छततो नो वृष्टिमेरगस्वाहा। शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां देवसदनम्। भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत्। अग्निमारुतयोर्भूतिः आदित्यः सोमो नमः। त्रिगागुषं जमदग्नेः कस्य वश्य त्रिगायुषं यद्देवानां त्रिगायुषं तन्मे अस्तु त्रिगायुषं। दीर्घायुत्वाय बलाय शताय शतं च वर्धते त्रिगायुषम्। आपोहिष्ठामयो भवस्तान ऊर्ते दधातनां महेरणागदक्षसे यो वश्यविदमोरसस्तस्य भाजगते हनः कुशतीरिव मातरः तस्मा अरङ्गमामभोगः शिक्षका गजन्वधाम् आपोदनगधाचनः। मंत्रहीनं क्रियाहीनं भक्तिहीनं हुताशनां यद्धृतं मया देव परिपूर्णं तदस्तु ते। प्रागश्चित्तान्यशेषानि होमकर्मात्मकानि वै यानि तेषामशेषाणां कृष्णानुस्मरणं परं। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वं श्री श्रीनिवासार्पणमस्तु। ब्रह्मणे नमः सोमाय नमः पुनःपात्यर्घ्याचमनं समर्पयामि। ब्रह्मणे नमः सोमाय नमः सर्वोपचारान् समर्पयामि। अग्निपुरुषाय नमः पुनःपात्यर्घ्याचमनं समर्पयामि। अग्निपुरुषाय नमः गुणोपहारं निवेदयामि। आज्योपहारं समर्पयामि। सर्वोपचारान् समर्पयामि। भगवत्समारोपणं सर्वं श्रीभूनीला समेत श्री श्रीनिवासार्पणमस्तु। सर्वं श्री भूनीला समेत श्रीनिवासार्पणमस्तु कह करके अर्चक स्वामी ने भगवान के विवाह महोत्सव के विवाह होम की पूर्णाहुति संपन्न कर दी है। भगवान का यह परम पवित्र विवाह तिरुमला के पावन क्षेत्र से अब वारणमायरम का पवित्र पारंपरिक कैंकर्य पूर्ण किया जा रहा है। इसमें अर्चक स्वामी एवं हनुमाचार्य महाराज के वंशज इसमें भाग लेते हैं। यह परम पवित्र कैंकर्य वारणमायरम कहलाता है। अब अर्चक स्वामी भगवान के समक्ष जा कर के उनके पुष्पमाला को दोनों माताओं को बारी बारी से पहनाएंगे। पहले उनके अंग वस्त्र को उतार करके प्रणाम किया। अब उनकी जो पुष्पमाला है परम पवित्र भगवान परम पिता की परब्रह्म वेंकटेश्वर स्वामी बालाजी की इस परम पवित्र पुष्पमाला को दोनों वधुओं को, उभय देवियों को, माता श्रीदेवी को एवं माता भूदेवी को बारी बारी से पहनाया जा रहा है। और इस पुष्पमालांतरण के पश्चात दोनों माताओं को भगवान के ही सिंहासन में प्रतिष्ठित कर दिया जाएगा। उनके अगल बगल दोनों माताएं आ जाएंगी और हमें परमपिता परमेश्वर श्री वेंकटेश्वर स्वामी बालाजी उभय देवियों के साथ दर्शन देंगे। आहा, कितना सुंदर स्वरूप है भगवान का। हमारे मन को आनंदोल्लास से सरोवार करता हुआ यह स्वरूप बड़ा ही मनोहारी स्वरूप है। भगवान का यह परम पिता का यह सुंदर स्वरूप अपने हृदय में प्रतिष्ठित कर लेवें, तभी जाकर के हमें इसका पूर्ण लाभ मिल सकता है। आइए हम सब भगवान को प्रणाम करें। ये देखिए, ये सब जो भक्तगण हैं, दंपत्ति हैं, इन सब को यहाँ पर प्रवेश दिया गया है। ये यहाँ प्रवेश केवल दंपतियों को ही दिया जाता है, क्योंकि यह विवाह महोत्सव है भगवान का और अत्यंत ही पुण्यप्रद माना जाता है यह विवाह महोत्सव। यहाँ पर इस परम पवित्र विवाह महोत्सव को देख करके ये सब धन्य हो रहे हैं और इस क्षण अपने सांसारिक कामनाओं को भूल करके भगवान के प्रति पूर्णतः समर्पित हैं, भक्ति प्रदर्शित कर रहे हैं। आइए हम भी परम पिता को प्रणाम करें, दोनों जगन माताओं को प्रणाम करें और इस जीवन में अपने आप को धन्य करें। పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి वीणा वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।